पवित्रेण वसो सूर्यश्च रश्मिभिः धृतेनाश्रावयामे नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नेत्रीनग्रीवाय च नमः शितकण्ठाय च नमः कमलदिने च विक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विष्ठाय च नमो मेढुष्टमाय च शिवते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो घृतेनाश्रावयामे घृतस्नानानन्तरं मधु ॐ मधुमातारिताय ते मदक्षरन्ति सिन्धवः माध्वेर्नः सन्तोषदेः मधुनक्तमदोषमधुमत्पार्थिवकं रजः मधुज्योरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागम् अस्तु सूर्यः माद्दीर्घावो भवन्तु नः मधुना श्रावयामे नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो च कन्याय च उद्नियाय च नमः सोऽप्याय च प्रतिसर्गाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः सोऽप्याय च प्रधान्याय च नमो वन्याय च क्षाय च नमो बिल्विने च कवचिने च नमः श्रुताय च सेनाय च नमो अदिन्दव्याय च हनन्याय च नमः दृष्टवे च नमः वृक्षाय च नमः धूताय च प्रहिताय च नमः निषङ्गिने च नमः निषङ्गिने च शिजुमते च नमः तीक्ष्णे शिवे पाठ्याय च नमो वर्षाय च नमो मेघ्याय च विद्युत्याय च तदनन्तरः शर्करा ॐ स्वादुत्पवस्वदिव्याय जन्मने स्वादुरिन्द्राय सवेतनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमां प्रदाभ्यः नम ऐत्रियाय च ताप्याय च नमो भाट्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च हर ॐ हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च ऋणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमः अन्त्रे च हनीषे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च भुजोपवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च पूर्याय च नमः पारयाय च नमः प्रतरणाय चोत्तरणाय च नमः तारयाय च लाढ्याय च नमः शिष्प्याय च पेण्याय च नमः सिकत्याय च प्रभात्याय च ॐ याक्ष्मणेर्यापलायाश्चपुष्पायाश्चपुष्पिने येषां वृषाणामेषां पशूनां माभेर्मारोमो येषां किञ्चनामवत् या ते रुद्रशिवा तनो शिवा विश्वाहवेशजे शिवा रुद्रस्य वेशजे तया नो मृतजीवसे इमागं रुद्राय तपसे कवर्तिने क्षयत्पेराय प्रवरामहे वदिं यथा नः सर्वमिज्जगते क्ष्माकं सुमना असुत अद्य भोजते भक्ता प्रथमो देव्यो विशक अहेगुंश्चतरवान् जिम्वयन् सर्वाच्चियादान्यः असव्यस्ताम्रो अरुणोदबभ्रुस्सुमङ्गलः हे देवागुं रुद्रा अभितो देक्षु श्रुताः सहस्रजो वैशाखं हेन एव हे असव्योपसर्वतिनीलग्रीवो विलोहितः उदैरन् गोवा अदर्शन्नदर्शन्नदहारयः उदैरन् विश्वाभूतानि सदृष्टो हृदयादीनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेरुषे देव्यो करं नमः प्रमुञ्जधन्वनस्भवयोराग्निजोरज याश्चते हस्तैषवः पराता भगवो भव अवतत्यधनुष्वगं सहस्राक्षते शुते निषेरजल्यानां मुखा शिवो नः सुमना भव विद्यं धनुः प्रवर्जिनो विजयो भानवागम् उत अनेशन्नस्येष आवरस्य निषङ्गतिः यादेः तिर्मेडिष्टमहस्ते बभूव ते धनुः तयास्तुभाभ्यामुदते नमो बाहुभ्यां तवदन्वने परितेदन्वनो हेतिरस्मान् पुनस्तविश्वतः अथो यजुदिस्तवारे अस्मन्विदेहितं नमः शम्भवे नमः ॐ कुङ्कुमं कार्जनं दिव्यां कामिन्यां कामसम्भव कुङ्कुमेनार्चितः शम्भो अदशान्तिं प्रयश्च मे
नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च नमो दूरे वदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोपवे च नमः शिङ्कराय च मयस्कराय च नमः शिवाय शिवतराय च नमस्ते नृत्याय च कूर्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तारयाय च लास्याय च नमः शिष्टाय च वेन्द्याय च नमः सिकत्याय च प्रकाश्याय च नमः हिरण्याय च प्रपद्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च भुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शुभविष्ठाय च नमो मेरिष्टमाय च అదే పోయించాను తెప్పించాను రేపు ఇస్తే బాగుంటుంది బాగున్నారు కదా హరిద్రా కుంకుమోదకేన స్నానానందరే తదనంతరః పరమానంద సౌరభ్యం పరిపూర్ణదిగంధరం గృహాణ పరమం గంధం కృపయా పరమేశ్వరः గంధద్వారాంతరాదరేషాం నిత్యవిష్టాం గరేషిణే ఈశ్వరేకం సర్వభూతానాం త్వామిహో వక్వయే శ్రేయోన్ గంధాక్షతం చ పుష్పం చ వస్త్రాభరణదేవకం నివేదరంజతామూలం అర్చనం ద్రష్టవం భవేత్ यस्ते अन्यो विदद्वज्रसहस्कृतेन सहसा सहस्रद मञ्जुरिन्द्रो वन्युरेवासदेवो वन्युरो जावरणो जातवेदाः मञ्जुरशीर्याः पाहिनो मन्यो तपसा सुजोषाः अवे मन्यो तपस्तवे यान् तपसा युजा विजयशत्रोन् अमित्रः वृत्रः दस्युः विश्वा ओम त्रयंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मोक्षे यमामृतात् ओम भद्रं करणे विष्णुयावामदेवाः भद्रं वक्षेमाक्षभिर्यजत्राः स्त्रीरङ्गे स्तुष्टुवागं स्वस्तनोभिः विषेमदेवहितं जनस्तिनः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नरबृहस्पतिर्दधातु दिवसोदकेन स्नापयामि पुनश्चित्रोदकस्नानो ओम आपविष्टामयोगवस्थानमोरज्येतदातन महेरणाय दक्षिणेयो वश्यवतमोरथस्तस्य वादिनदेहनः विशतेरिपमातरः तस्मारङ्गमापमो यस्यक्षयाय जन्मनः पापो जनयताजनः परमानन्दमोदाब्दो निबद्धनिजमूर्तके साङ्गोपाङ्गविदं स्नानं कल्पयामि प्रसीद मे स्नानमन्दुषमोरस्वान् पक्षीने पवित्रेण वसो सूर्यस्य रश्मिभिः धृतेन स्नापयामि नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नेत्रीनद्वीवाय च नमः शितकण्ठाय च नमः कपर्दिने च भुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शुभविष्ठाय च नमो मेढुष्टमाय च शिवते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो घृतेन स्नापयामि घृतस्नानानन्तरमधु ओम मधुमातारिताय ते मधुक्षरन्त सिन्धवः माद्वेर्नः सन्तोषदेः मधुनक्तमधोषिमधुमत्पार्थिवकं रजः मधुज्योरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागम् अस्तु सूर्यः माद्दीर्घावो भवन्तु नः मधुना स्नापयामि नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रकल्पाय च नमो च कन्याय च पत्न्याय च नमः सोऽप्याय च प्रतिसर्गाय च नमः याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः सोऽप्याय च प्रधान्याय च नमो वन्याय च भिक्षाय च नमः बिल्विने च कवचिने च नमः श्रुताय च सेनाय च नमो अदिन्दव्याय च हरण्याय च नमः दृष्टवे च नमोच्चाय च नमः धूताय च प्रहिताय च नमः निषङ्गिने च नमः शङ्किने च शिजुमते च नमस्तीक्ष्णे शिवेवाढ्याय च नमो वर्षाय च नमो मेघ्याय च विद्युत्याय च तदनन्तरः
शर्करा ॐ स्वादुत्पवस्वदिव्याय जन्मने स्वादरिन्द्राय सवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाम् अदाभ्यः नम ऐत्रियाय च ताप्याय च नमो भात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च हर ॐ हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च ऋणाय च नमः शृङ्गाय च पशुपतये च नमः उक्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमः अन्त्रे च हनीशे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च विलोपवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च पूर्याय च नमः पारयाय च नमः प्रतरणाय चोत्तरणाय च नमः तारयाय च लाढ्याय च नमः शिष्प्याय च पेण्याय च नमः सिकत्याय च प्रभात्याय च ओम याक्पणेर्यापलायाश्चपुष्पायाश्चपुष्पिने बृहस्पते प्रसदास्पारमञ्जन् पदम्मसः नारीकेलपरसोदकेन आपो वा इदमासंसलितरे पुष्करभरणे समभवतु तस्यां धर्मणसिकामः समवर्तते त्रिकाव्यभूषणे एव ब्रवाणो देवो देवानां जनिमा भवत्ते महिव्रतः शुचिबन्धुपावकापदापराहो द्वेद्रेवन् ओम नमो हिरण्यवाहवेशे नान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सुस्तिञ्जराय त्रिजेवते वृक्षेणां पतये नमो नमो रुद्रशाय व्याधिनेन्नां पतये नमो नमो हरिकेशाय उपवेदिने पुष्ठानां पतये नमो नमः भुवस्येत्येजगदां पतये नमो नमः रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय स्तवतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमः भुवन्तये वारिवस्कृतां योषधीनां पतये नमो नमः उच्छेर्घोषाय कृन्दयते पथ्येनां पतये नमो नमः ब्लुषाय व्याधिनेन्नां पतयमासंसलितमेव सुप्रजापतिरेकः पुष्करभरणे स्वभवतु तस्यां धर्मनिष्कामस्समवर्तत इदगुं सृजेयमिति नारीकेलफलरसोदकेन श्रावयामि ओम द्रावे अंधसुस्पदेदनेत्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माधेर्मा रोमो येषां नित्रावद ज्ञाते रुद्रशिवातनोरघोरापावगाशिने तयानस्तनवाशन्तमया गिरिशन्ताभिचाकशेः यामिषं गिरिशन्तहस्ते वर्षस्तवे शिवां गिरित्रदां कुर्माहिवं से पुरुषं जगत् शिवेनोत्सात्वा गिरिशाच्छावदावसे यथा न सर्वमिज्जगते इक्ष्माकं समना असत अद्य भोजदति वक्ताप्तेषाकं हेद एमहे असव्योपसरवदनीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नदहारयः उदैनं विश्वाभूतानि सदृष्टो मृडयादीनः नमो अस्त्रीलग्रीवाय सहस्राक्षाय वेडशे ततो यत्सत्त्वानो हन्तेभ्यो करं नमः प्रदन्मने पुनःशुद्धोदकस्राणां उपाभ्यामुदते नमो बाहुभ्यां तवदन्मने हरितेदन्मनो हेतिरस्मान् विरक्त विश्वतः अथो य इति दिस्कवारे अस्मन्निदेहितम् नमः शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय नमः देवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि